शूद्रो अजायत चंद्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत नाभ्या आसीदन्तरिक्षम् शीर्ष्णोद्यौ समभवत पद्भ्यां भूभिर्दिशश्रोत्रात् तथा लोकागम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदन्ते भागा पुरस्ताद्यमुदाजहार चक्रः प्रविद्वान् प्रतिशस्यदस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था यजनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सजन्ते यत्र पूर्वे साध्याः सन्ति देवाः अभ्यस्तम्भोधः पृथिव्येनाच्च विश्वकर्मणः समवर्तदाभिः तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेकं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे तमसः परस्तात् तमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्यः आदपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुजाय ब्राह्मणे रुजं ब्राह्मणजनजन्तः देवा अग्रे तत्कुर्वन् यः वैवं ब्राह्मणो विद्यात् तस्य देवा असनुवसे श्रीश्च ते लक्ष्मीश्च पत्न्योः अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तम् इष्टं मनिषाणा अमुं मनिषाणा सर्वं मनिषाणा ॐ तत्संयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्ववन्ति गातु भेषजं शन्नो अस्तु द्विपदे चतुष्पदे ॐ शान्तिः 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 ॐ हिरण्यवर्णां हरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्द्यायं कामश्वं पुरुषामहम् अश्वपूर्वामृतमध्यां हस्तिनादप्रबोधिनीं श्रीरजं देवीमुपह्वये श्रीर्मा देवेजुषताम् कांसोऽस्मितां हिरण्यप्राकारामाद्रां वरन्तीं तृप्तां तर्पयन्तीं लक्ष्मीस्मितां पद्मवर्णां नामिकोपक्रेश्रियं चन्द्रां प्रभासां यशसां वरन्तीं श्रियं लोके देवदुष्टामुदारां तां अग्निनीं शरणमहं प्रपद्ये लक्ष्मीर्मेरस्य कान्तवां वृणे आदित्यवर्णे तपतोऽधिजातो वनस्पतिस्तववृक्षोऽधबिल्वः तस्य फलानितमायान्तरायाश्च बाह्यालक्ष्मीः उपैमान् देवसखीतिश्च मणिनाथः प्रादुर्भूतोऽस्मिनाश्रेष्ठिर्वीर्यवृद्धिं ददातु मे क्षुब्धिवासानां ज्येष्ठां लक्ष्मीर्नाशयाम्यहम् अभूतिमसवृद्धिं च सर्वान् निर्णुदमे गृहात् गन्धर्वारान्तरादर्शां नित्यपुष्टां करीशनीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं श्रीर्मे भजतु अलक्ष्मीर्मे नश्यतु मनसः काममाकोटिं वाचस्तत्यमसीमहि वसूनां रूपमन्नस्य मयि श्रीश्रियताञ्जसः कर्तवेन प्रजा भूता मयि सम्भवकर्तमा श्रियं वावदमे कुले मातरं पद्ममारिणीम् आपस्सुजन्तुसृक्षानुष्ठीतवसमे गृहे निजदेवीं मातरं श्रियं वावदमे कुले आर्द्रां पुष्करणीं पुष्टिवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यकर्णीं यष्टिगणां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां महावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योश्वान् हृदयं पुरुषानहम् आदेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात्।
ఓం భద్రం కర్ణేభిः శృణుయామదేవాः భద్రం పశ్యేమాక్షభిర్యజత్రాः స్థిరైరంగైः సుష్ఠువాగుంసస్తనూभिः యశేమ దేవహిतं గిరాజుः స్వస్తి న